Hello dear students, how are you all? I hope that you are good and doing well. तो जैसा कि मैंने 6 बजे बताया था कि मैं सारे निबंध को लेकर के आऊँगी, उसी वादे के मुताबिक मैं 7 बजे आप लोग को ये सारे निबंध को प्रोवाइड कर दे रही हूँ ताकि आप लोग को कोई भी दिक्कत ना हो इसे पढ़ने में। तो बिना देर करते हुए हम शुरू करते हैं क्योंकि सुबह 3 मार्च को आप लोग का पेपर जो है। देखो सबसे पहला निबंध क्या है हमारा, नीति शास्त्र निबंध, यानी कि नीति शास्त्र का निबंध जिसे कि हम कहेंगे सदाचार निबंध। आमुख सद्गुणस्य अर्थः सद्वृत्तेः नैतिकमूल्यानां च अनुसरणं भवति। अस्माकं जीवनं सार्थकं समृद्धं च कर्तुं साहाय्यं करोति। गुणस्य महत्त्वं ज्ञातुं तस्य नानापक्षं विचारयामः। नैतिकतायाः महत्त्वम् अस्माकं जीवने सदाचारस्य बहवः महत्वपूर्णाः भूमिकाः सन्ति, यानी कि हमारे जीवन में सदाचार की बहुत महत्वपूर्ण भूमिका है। सबसे पहला क्या है, नैतिक मूल्यानां पालनम, नैतिक मूल्यों का पालन करना। सदाचारः अस्मान् नैतिक मूल्यानां अनुसरणं कर्तुं साहाय्यं करोति, यथा सत्य अहिंसा दया च। सामाजिक संबंधानां सुदृढीकरणं सद्गुणः अस्माकं सामाजिक संबंधान् सुदृढं कर्तुं साहाय्यं करोति, यतः अन्येषां प्रति आदरः सहानुभूतिश्च भवितुं साहाय्यं करोति। तीसरा क्या है, आत्मसम्मानम् आत्मविश्वासं च वर्धयति। सदाचारः अस्माकम् आत्मसम्मानम् आत्मविश्वासं च वर्धयितुं साहाय्यं करोति, यतः अस्माकं कर्मणां गर्वं कर्तुं साहाय्यं करोति। चौथा वाला, समाजस्य सकारात्मक परिवर्तनम् आनयितुं। सद्गुणः समाजे सकारात्मक परिवर्तनम् आनेतुं साहाय्यं करोति, यतः अन्येषां प्रति सहानुभूतिं करुणा च भवितुं साहाय्यं करोति। गुणाः गुणस्य केचन महत्वपूर्णाः गुणाः सन्ति। पहला, सत्यम, सदाचारी सत्यम अनुसृत्य असत्यं परहरति। अहिंसा, गुणवान् अहिंसाम् अनुसृत्यं परेषां क्षति न करोति। दया, सद्गुणी मनुष्यः दयालुताम् आचरति। सद्गुणी मनुष्य दया का आचरण करता है। परेषां प्रति सहानुभूतिशीलं च भवति, अगर कोई व्यक्ति परेशान हो तो उसके प्रति सहानुभूति रखता है। सहानुभूति, सद्गुणी व्यक्तिः सहानुभूतिम् अनुसृत्य परस्य दुःखं च अवगच्छति। निगमन, अस्माकं जीवनं सार्थकं समृद्धं च कर्तुं सदाचारः सहायकः भवति। नैतिकमूल्यानाम् अनुसरणं सामाजिक संबंधानां सुदृढीकरणम् आत्मसम्मानम् आत्मविश्वासं च वर्धयितुं समाजे सकारात्मक परिवर्तनं च आनेतुं साहाय्यं करोति। अतः अस्माभिः गुणस्य महत्त्वं ज्ञात्वा तस्य गुणानाम् अनुसरणं करणीयम्।
अगला निबंध है हमारा सदाचार का खत्म हुआ। अब हम देखेंगे यातायात नियम। निबंध आमुखम अस्माकं दैनन्दिन जीवने यातायात नियमानाम् अतीव महत्वपूर्णा भूमिका अस्ति। एते नियमाः अस्मान् सुरक्षिततया व्यवस्थिततया च मार्गेषु यात्रां कर्तुं साहाय्यं कुर्वन्ति। परन्तु बहुवारं वयम् एतान् नियमान् न अनुसराम येन मार्ग दुर्घटना भवति। अतः वयं यातायात नियमानाम् अनुसरणं कृत्वा मार्गेषु सुरक्षितरूपेण यात्रां कुर्मः इति अत्यावश्यकम्। कहने का मतलब ये है कि यातायात के नियमों का पालन करना हमारे लिए बहुत अच्छी बात है, परंतु करना भी चाहिए। लेकिन कई बार कुछ लोग यातायात के नियमों का पालन नहीं करते तो सड़क दुर्घटना हो जाती है। यातायात नियमानां महत्वम। यातायात नियमानां अनुसरणम अतीव महत्वपूर्णम अस्ति। यातायात के नियम का अनुसरण करना बहुत ही महत्वपूर्ण है। पहला, सड़क दुर्घटनानां निवारणम्। यातायात नियमानाम् अनुसरणं कृत्वा मार्गदुर्घटनानां निवारणं कर्तुं शक्यते। यातायात के नियमों का पालन करने से सड़क की दुर्घटनाओं का निवारण किया जा सकता है। दूसरा, मार्गेषु क्रमः निर्वाह। यातायात नियमानाम् अनुसरणं कृत्वा मार्गेषु व्यवस्थां निर्वाहयितुं शक्यते। जीवन सम्पत्त्याः सुरक्षा। यातायात नियमानाम् अनुसरणं कृत्वा जीवन सम्पत्त्याः रक्षणं कर्तुं शक्यते। चौथा, यातायातस्य गतिं वर्धयितुं। यातायातस्य नियमानाम् अनुसरणं कृत्वा यातायातस्य वेगं वर्धयितुं शक्यते। यातायात नियमानाम् अनुसरणं कथं करणीयम्। यातायात नियमानाम् अनुसरणं कर्तुं केचन युक्तयः अत्र सन्ति। पहला, मार्गेषु धैर्यं धारयतु। मार्गेषु धैर्यं धारयतु मा त्वरितम्। देखो, जो भी समझ में आ रहा हो लिखते जाना, कॉपी पेन ले करके बैठो। हेडिंग को तो कम से कम नोट डाउन कर लो, क्योंकि एग्जाम में आएगा तो अगर हेडिंग ही नहीं पता तो लिखोगे कैसे। अगला सेकेंड पॉइंट है यातायात संकेतानां पालनम। यातायात संकेतानां आज्ञापालनं कुर्वन्तु तेषाम् अवहेलनां न कुर्वन्तु। यातायात के नियमों का पालन करना चाहिए, उसकी अवहेलना नहीं करनी चाहिए। तीसरा, मार्गेषु सावधानीपूर्वकं चरन्तु। मार्ग पे सावधानीपूर्वक चलना चाहिए। मार्गेषु सावधानीपूर्वकं गच्छन्तु। स्वस्य परिवेशस्य अवलोकनं कुर्वन्तु। चौथा, यातायात नियमानां पालनम। यातायात नियमानाम् अनुसरणं कुर्वन्तु तेषाम् अवहेलनां न कुर्वन्तु। निगमन, अस्माकं दैनन्दिन जीवने यातायात नियमानाम् अतीव महत्वपूर्णा भूमिका अस्ति। एतेषां नियमानाम् अनुसरणं कृत्वा वयं मार्गदुर्घटनानां निवारणं मार्गेषु व्यवस्थां स्थापयितुं जीवनस्य सम्पत्तिस्य च रक्षणं यातायातस्य वेगं च वर्धयितुं शक्नुमः। अतः वयं यातायात नियमानाम् अनुसरणं कृत्वा मार्गेषु सुरक्षितरूपेण यात्रां कुर्मः इति अत्यावश्यकम्।
व्यायाम निबंध, व्यायाम के ऊपर निबंध। आमुख, अस्माकं जीवने व्यायामस्य अतीव महत्वपूर्णः भूमिका अस्ति। 2 निबंध हमारे पूरे हो गए, सदाचार के ऊपर, यातायात के ऊपर। ये हमारा तीसरा निबंध शुरू हो रहा है व्यायाम के ऊपर। अस्माकं जीवने व्यायामस्य अतीव महत्वपूर्णः भूमिका अस्ति। अस्माकं शरीरं मानसिकं च स्वास्थ्यं निर्वाहयितुं साहाय्यं करोति। व्यायामेन अस्माकं शरीरं दृढं भवति, मांसपेशिकानां दृढीकरणं भवति, हृदयं स्वस्थं च भवति। व्यायामस्य लाभाः, व्यायामेन अस्माकं बहवः लाभाः प्राप्यन्ते। शारीरिकस्य स्वास्थ्यं, शारीरिक स्वास्थ्यं, व्यायामेन अस्माकं शरीरं सुदृढं भवति, मांसपेशिः सुदृढाः भवन्ति, हृदयं स्वस्थं च भवति। मानसिक स्वास्थ्यं, व्यायामेन अस्माकं मानसिकस्वास्थ्यस्य अपि लाभाः भवन्ति। अस्माकं तनावात् चिन्ताभ्यां च निवारयति। वजनक्षय, व्यायामेन अस्माकं वजनं न्यूनीकरोति, येन अस्माकं शरीरस्य अनेकरोगाणां रक्षणं कर्तुं शक्यते। ऊर्जा वर्धयति, व्यायामेन अस्माकम् ऊर्जा वर्धते, येन वयं दैनन्दिनकार्यं सुलभतया कर्तुं शक्नुमः। व्यायामस्य प्रकाराः, व्यायामस्य अनेकाः प्रकाराः सन्ति। व्यायाम के कई सारे प्रकार हैं, जैसे कि हृदय व्यायाम। हृदय व्यायामेन अस्माकं हृदयं स्वस्थं भवति। अस्मिन् धावनं सायंकालान्तरं च अन्तर्भवति। सेकेंड है स्ट्रेंथ ट्रेनिंग। स्ट्रेंथ ट्रेनिंग, अस्माकं मांसपेशिः दृढाः भवन्ति। अस्मिन् भारस्य उत्थापनं, पुश अप, स्क्वाट च अन्तर्भवति। तीसरा है योग। योगः अस्माकं शरीरं मानसिकं च स्वास्थ्यं निर्वाहयितुं सहायकः भवति। अस्मिन् विविधानां प्राणायामानां च अभ्यासः अन्तर्भवितु। निगमन, अस्माकं जीवने व्यायामस्य अतीव महत्वपूर्णा भूमिका अस्ति। अस्माकं शारीरिकं मानसिक च स्वास्थ्यं निर्वाहयितुं साहाय्यं करोति। व्यायामेन अस्माकं शरीरं दृढं भवति, मांसपेशिकानां दृढीकरणं भवति, हृदयं स्वस्थ च भवति। अतः अस्माभिः नियमितव्यायामस्य आदतिः विकसितव्याः। 3 निबंध के बाद चौथा निबंध हमारे सामने है, जो कि है परोपकार पर निबंध। आमुख, परोपकारस्य अर्थः अन्येषां साहाय्यं करणं, तेषां कृते किमपि कर्तुं च। परोपकार का अर्थ दूसरे की सहायता करना है। एषः एकः गुणः अस्ति यः अस्माकं परेषां प्रति सहानुभूतिं करुणा च भवितुं साहाय्यं करोति। दानकार्यं कृत्वा अस्माकं जीवने सकारात्मक परिवर्तनं भवति। अस्माकं समाजे अपि उत्तमप्रभावः भवति। परोपकारस्य महत्त्वं, परोपकारस्य महत्त्वम् अपारम् अस्ति। परोपकार का महत्व अपार है। अन्यस्य सहायता, दानं कृत्वा वयम् अन्येषां साहाय्यं कर्तुं शक्नुमः, तेषां जीवने सकारात्मकं परिवर्तनं च आनेतुं शक्नुमः। समाजस्य एकता सहकार्यं च, दानं कृत्वा वयं समाजे एकतां सहकार्यं च प्रवर्धयितुं शक्नुमः। आत्मसन्तुष्टिः,
दानं कृत्वा वयम् आत्मसन्तुष्टिः अनुभवाम तथा च अस्माकं जीवने सकारात्मकपरिवर्तनानि आगच्छन्ति। परस्य प्रति सहानुभूतिः करुणा च दानं कृत्वा परेषां प्रति सहानुभूतिः करुणां च भवति। परोपकारस्य उदाहरणानि परोपकारस्य अनेकानि उदाहरणानि सन्ति। दानकर्म अस्ति येन वयम् अन्येषां साहाय्यं कर्तुं शक्नुमः। स्वयंसेवा अपि एकं दानकार्यम् अस्ति यस्य माध्यमेन वयम् अन्येषां साहाय्यं कर्तुं शक्नुमः। अन्येषां सहायतां करणम् अपि दानकार्यं भवति यस्य माध्यमेन वयम् अन्येषां जीवने सकारात्मकं परिवर्तनम् आनेतुं शक्नुमः। समाजसेवाकरणम् अपि दानकार्यम् अस्ति यस्य माध्यमेन वयं समाजे सकारात्मकं परिवर्तनम् आनेतुं शक्नुमः। इसके बाद अगला है हमारा विद्या महत्व निबंध, यानी कि विद्या के महत्व पर निबंध। आमुख अस्माकं जीवने शिक्षायाः अतीव महत्वपूर्णा भूमिका अस्ति। अस्माकं ज्ञानम् अवगमनं च प्रददाति यस्य माध्यमेन वयं स्वजीवनस्य उन्नतिं कर्तुं शक्नुमः। ज्ञानः विना अस्माकं जीवनम् अपूर्णम् अव्यवस्थितं च स्यात्। अतः विद्यायाः महत्वम् अतीव उच्चम् अस्ति। ज्ञानस्य महत्वम् विद्यायाः बहु महत्वम् अस्ति। ज्ञानम् अवगमनः च ज्ञानम् अस्माकं ज्ञानम् अवगमनः च प्रददाति यस्य माध्यमेन वयं स्वजीवने सुधारं कर्तुं शक्नुमः। व्यक्तिगत विकास शिक्षा अस्माकं व्यक्तिगत विकासस्य अवसरान् प्रददाति यस्य माध्यमेन वयं स्वलक्ष्यं प्राप्तुं शक्नुमः। सामाजिक विकासः शिक्षा अस्माकं सामाजिक विकासस्य अवसरान् प्रददाति यस्य माध्यमेन वयं स्वसमाजस्य उन्नतिं कर्तुं शक्नुमः। चौथा आर्थिक विकासः शिक्षा अस्माकं आर्थिक विकासस्य अवसरान् प्रददाति यस्य माध्यमेन वयं स्वजीवने सुधारं कर्तुं शक्नुमः। स्वतन्त्रता आत्मसम्मानं च शिक्षा अस्माकं स्वतन्त्रता आत्मसम्मानं च प्रददाति यस्य माध्यमेन वयं स्वजीवने सुधारं कर्तुं शक्नुमः। ज्ञानस्य स्रोतः तत्र अनेके विद्यास्रोताः सन्ति। विद्यालयः शिक्षायाः महत्वपूर्णः स्रोतः अस्ति। पुस्तकालयः ज्ञानस्य महत्वपूर्णः स्रोतः अस्ति। अन्तर्जालं ज्ञानस्य महत्वपूर्णः स्रोतः अस्ति। शिक्षकाः ज्ञानस्य महत्वपूर्णः स्रोतः भवन्ति। अनुभवः ज्ञानस्य महत्वपूर्णः स्रोतः अस्ति। निगमन अस्माकं जीवने शिक्षायाः अतीव महत्वपूर्णा भूमिका अस्ति। अस्माकं ज्ञानम् अवगमनं च प्रददाति यस्य माध्यमेन वयं स्वजीवनस्य उन्नतिं कर्तुं शक्नुमः। शिक्षाः बहु महत्वं वर्तते। अस्मान् व्यक्तिगत सामाजिक आर्थिक स्वतन्त्रतायाः अवसरान् प्रददाति। अतः अस्माभिः शिक्षायाः महत्वं ज्ञात्वा तदर्थं प्रयत्नं करणीयः।
तो ये हो गई मेरी पूरी वीडियो। आई होप कि आप सभी लोग को समझ में आ गया होगा और आप लोग को ये वीडियो बहुत ज़्यादा अच्छी लगी होगी। देन व्हाट यू पीपल हैव टू डू, you have to subscribe the channel, like the video, share with your friends, and if you have any doubt in your mind then you can comment me. Take care, bye bye, see you in the next video.